भवत्याः मम नाम सुहासिनी अस्ति भवती कस्यां कक्षायां पठति अहम् अष्टमकक्षायां पठामि भवत्याः मातुः पितुः च नाम किम् मम मातुः नाम पुष्पा पितुः च नाम प्रकाशः अस्ति भवति कुत्र निवसति अहम् रांची नगरे निवसामि भवतः विद्यालयस्य नामकिम् मम विद्यालयस्य नाम राजकीय अस्ति भवतः कक्षाध्यापकः कम् विषयं पाठयति

अत्र कविताः सन्ति कथाः सन्ति नाटकानि सन्ति आमां नाटकं तु अस्माभिः क्रीडितुमपि शक्यते भवान् काम-काम भाषां वक्तुं शक्नोति अहम, संस्कृत हिंदी, आंगला खासी निकोबारी इत्यादि भाषाः वक्तुं शक्नोमि भवतयाः गृहे भोजनं कः पचति मम गृहे मातापितरौ उभौ अपि भोजनं पचतः भवतीं विद्यालयं कः प्राप्तयति माम कदाचित माता कदाचित च पिता पितावित्यालयम् प्रापयति। शिक्षकाभिभावक मेलनार्थम कह आगच्छति। शिक्षकाभिभावक मेलनार्थम कदाचित माता कदाचित च पिता आगच्छति। भवते भोजनार्थम केम रोचते? मयम भोजनार्थम यवागूरोचते। भवतः क्षेत्रे कस्य फलस्य उपलब्धिः अधिका भवति अस्माकं क्षेत्रे दृढबीजं पपीतकं च आधिक्येन प्राप्येते किन्तु मह्यं कदलीफलं रोचते भवति प्रातः कदा उत्तिष्ठति अहं प्रातः शडवदने उत्तिष्ठामि अपि भवती व्यायामम करोति आम अहम् योगाभ्यासम् करोमि किम भवत्याः विद्यालये कश्चित योगशिक्षकः अस्ति आम अस्माकं विद्यालये एका योगशिक्षिका अस्ति सा अस्मान् योगम्

अपी भवान वीडियो गेम क्रीडति न वीडियो गेम मयहम न रोचते मयम् क्रीडांगने क्रीडनम् रोचकते यथा कबड्डी भवतयाह क्षेत्रे का नदी प्रवहति मम क्षेत्रे गंगा नदी प्रवहति तस्याह तीरे उद्यानानि सन्ति वयं तत्र भ्रमणार्थं गच्छामः भवान् कुत्र भ्रमणार्थं गच्छति वयम् उद्याने भ्रमणार्थं गच्छामः अस्माकं नगरात् बहिः पर्वतः अस्ति तद् भ्रमणार्थं बहु उत्तमं स्थानं वर्तते किम भवत्याहाग्रामे कृषिक्षेत्रम् वर्तते? आम, अस्माकम् ग्रामे बहु कृषिक्षेत्रम् वर्तति, तत्र अरंण्यमपि वर्तति, तस्मिन् अरंणे एकः निर्चरहः अस्ति। किम भवता निर्चरहः दृष्टः? नहीं वा, किंतु दृष्टुमिच्छामि। मम ग्रामम् आगच्छतु अहं भवन्तं निर्झरं दर्शयिष्यामि ओहो अद्य अत्यन्तं उष्णता वर्तते सम्प्रति वृष्टिः भवेत् भवतः क्षेत्रे वातावरणं कीदृशं वर्तते तत्रत्यं वातावरणं सामान्यं उष्णं च भवति किं भवता मरुस्थलं दृष्टं न मया मरुस्थलं न दृष्टं तत्र तु अधिका उष्णता भवति आम् किन्तु रात्रौ सिकता शीतला भवति अहमपि मरुस्थलं द्रष्टुम् इच्छामि अहं पूर्वस्मिन् ग्रीष्मावकाशे सपरिवारं पर्वतेषु भ्रमणार्थं अगच्छम् तत्र शीतकाले बहु हिमं पतति भवतयाः रुचिकरं पर्व किम् अस्ति मम रुचिकरं पर्व दीपावली वर्तति दीपावली मयि हमपि रोचते किन्तु रङ्गोत्सवे मम अधिका प्रीतिः होल्यां वयं बहुरङ्गं क्रीडामः उत्सवेषु वयं बहुमिष्टान्नानि खादामः आम् यथा सेवैया इति ईदपर्वणः विशिष्टः पाकः वर्तते पर्वसमये मेलके भ्रमणम् अपि बहु रोचते आम् मह्यमपि भ्रमणं रोचते भवतः विद्यालये दिवसः कथम् आयोज्यते वयं राष्ट्रध्वजम् उत्तोलयामः राष्ट्रगानं गायामः खादामः एवमेव गणतन्त्रदिवसम् अपि आयोजयामः अक्टोबर् मासस्य द्वितीयदिनाङ्कं वयं स्वच्छतादिवसरूपेण परिपालयामहं विद्यालयेशु मात्रिभाषा अधिवसह अपि आयोजिते यो हि फ़ेब्रुवरी मासस्या एकविंशती दिनांके भवति भवतह ग्रीहे कह कह अस्ति मम ग्रीहे माता पितरो पितृभ्य पित्रिभ्यः जाये तथा च. अस्माकम् एका भगिनी वर्तते किं भवान् कदाचित् स्वस्य मातुलगृहं गच्छति आम् अहम् अवकाशदिनेषु मातुलगृहं गच्छामि तद् बहु आनन्ददायकं भवति तत्र मम मातामह मातामहि मातुलः मातुली मातृश्वसादयश्च सन्ति मम मातामही माम बहुकथाः श्रावयति किं त्वमपि स्वस्य मातुलगृहं गच्छसि आम् अहं तु मातुलस्य पितृभगिन्याः च उभयोः हो गृहं गच्छामि मम पितृभगिन्याः गेहे एकः शुनकः एका मार्जारी च वर्तेते मम गेहे तु गावः वत्साः च वर्तन्ते मम ग्रामे महिषः

ग्रीष्मावकाशे पर्वतेषु भ्रमणं रोचते तर्हि अस्मिन् अवकाशे कुत्र गंतु कामा अस्ति अहं तु अस्मिन् अवकाशे सिक्किमं काश्मीरं वा गन्तुकामा अस्मि मम इच्छा तु शीतावकाशे

किम करतुम इच्छति अहम् लेख कहां भवितुम इच्छामे? अहम् ग्रह व्यवसाये सहयोगम करिष्यामि। केद्रिश्या व्यवसा यहा। कृषि कर्म, उद्यान कर्म, आपनिक कर्म, वस्त्र विक्रयनम् इत्यादिनि। अहम राजनीतो गंतु काम अस्मे मम स्वप्नम एवरेस्ट पर्वतारोहण वर्तते अहम तो सैनिक भविम इच्छा